हैतदाह हिरण्यगो हिरण्यमाहैतदेतदाह हिरण्यम् हिरण्यगो हिरण्यमाह हिरण्यं ददाति ददाति हिरण्यमाह हिरण्यं ददाति ददाति हिरण्यगो हिरण्यं ददाति ज्योतिर्ज्योतिर्ददाति हिरण्यगो हिरण्यं ददाति ज्योतिः ददाति ज्योतिर्ज्योतिर्ददाति ददाति ज्योतिर्वै वै ज्योतिर्ददाति ददाति ज्योतिर्वै ज्योतिर्वै वै ज्योतिर्ज्योतिर्वै हिरण्यगो हिरण्यं वै ज्योतिर्ज्योतिर्वै हिरण्यं वै हिरण्यगो हिरण्यं वै वै हिरण्यं ज्योतिर्ज्योतिर्हिरण्यं वै वै हिरण्यं ज्योतिः हिरण्यं ज्योतिर्ज्योतिर्हिरण्यगो हिरण्यं ज्योतिरेवैव ज्योतिर्हिरण्यगो हिरण्यं ज्योतिरेव ज्योतिरेवैव ज्योतिर्ज्योतिरेव पुरस्तात् पुरस्तादेव ज्योतिर्ज्योतिरेव पुरस्तात् पुरस्तात् पुरस्तादेवैव पुरस्तात् धत्ते धत्ते पुरस्तादेवैव पुरस्तात् धत्ते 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 पुरस्तात् पुरस्तात् धत्ते सुवर्गस्य सुवर्गस्य धत्ते पुरस्तात् पुरस्तात् धत्ते सुवर्गस्य धत्ते सुवर्गस्य सुवर्गस्य धत्ते धत्ते सुवर्गस्य लोकस्य लोकस्य सुवर्गस्य धत्ते धत्ते सुवर्गस्य लोकस्य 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 सुवर्गस्य सुवर्गस्य लोकस्यानुख्यात्या अनुख्यात्यै लोकस्य सुवर्गस्य सुवर्गस्य लोकस्यानुख्यात्यै सुवर्गस्येति सुभागस्य लोकस्यानुख्यात्या अनुख्यात्यै लोकस्य लोकस्यानुख्यात्या अग्निधे अग्निधेनुख्यात्यै लोकस्य लोकस्यानुख्यात्या अग्निधे अनुख्यात्या अग्निधे अग्निधेनुख्यात्या अनुख्यात्या अग्निधे ददाति ददात्यग्निधेनुख्यात्या अनुख्यात्या अग्निधे अनुख्यात्या इत्यनोख्यात्यै ददाति ददात्यग्निधे अग्निधे ददात्यग्निमुखान् अग्निमुखान् ददात्यग्निधे अग्निधे ददात्यग्निमुखान् अग्निध इत्यग्निधे ददात्यग्निमुखान् अग्निमुखान् ददाति ददात्यग्निमुखानेवैवाग्निमुखान् ददाति ददात्यग्निमुखानेव अग्निमुखानेवैवाग्निमुखान् अग्निमुखानेवर्तो नृतो नेवाग्निमुखान् अग्निमुखान् एवर्तून् अग्निमुखानित्यग्निमुखान् एवर्तो नृतो नेवैवर्तून् प्रीणाति प्रीणात्युतो नेवैवर्तून् प्रीणाति प्रीणाति प्रीणात्युतो नृतोन् प्रीणाति ब्रह्मणे ब्रह्मणे प्रीणात्युतो नृतोन् प्रीणाति ब्रह्मणे प्रीणाति ब्रह्मणे ब्रह्मणे प्रीणाति प्रीणाति ब्रह्मणे ददाति ददाति ब्रह्मणे प्रीणाति प्रीणाति ब्रह्मणे ददाति ब्रह्मणे ददाति ददाति ब्रह्मणे ब्रह्मणे ददाति प्रसूत्यै प्रसूत्यै ददाति ब्रह्मणे ब्रह्मणे ददाति प्रसूत्यै ददाति प्रसूत्यै प्रसूत्यै ददाति ददाति प्रसूत्यै होत्रे होत्रे प्रसूत्यै ददाति ददाति प्रसूत्यै होत्रे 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 प्रसूत्यै प्रसूत्यै होत्रे ददाति ददाति होत्रे प्रसूत्यै प्रसूत्यै
प्रसूत्यै होत्रे ददाति प्रसूत्या इति प्रसूत्यै होत्रे ददाति ददाति होत्रे होत्रे ददात्यात्मात्मा ददाति होत्रे होत्रे ददात्यात्मा ददात्यात्मात्मा ददाति ददात्यात्मा वै वा आत्मा ददाति ददात्यात्मा वै आत्मा वै वा आत्मात्मा वा एष एष वा आत्मात्मा वा एषः वा एष एष वै वा एष यज्ञदेश यज्ञस्यैष वै वा एष यज्ञस्य यज्ञस्य यज्ञस्यैष एष यज्ञस्य यज्ञस्यैष एष यज्ञस्य यत् यज्ञस्य यज्ञस्य यद्धोता होता यज्ञस्य यज्ञस्य यद्धोता यद्धोता होता यद्यद्धोतात्मानमात्मानगो होता यद्यद्धोतात्मानम् होतात्मानमात्मानगो होता होतात्मानमेवैवात्मानगो होता होतात्मानमेवात्मानमेवैवात्मानमात्मानमेव यज्ञस्य यज्ञस्यैवात्मानमात्मानमेव यज्ञस्य यज्ञस्यैवैव यज्ञस्य दक्षिणाभिर्दक्षिणाभिर्यज्ञस्यैवैव यज्ञस्य दक्षिणाभिः यज्ञस्य दक्षिणाभिर्दक्षिणाभिर्यज्ञस्य यज्ञस्य दक्षिणाभिः सगोसन् दक्षिणाभिर्यज्ञस्य यज्ञस्य दक्षिणाभिः दक्षिणाभिः सगोसन् दक्षिणाभिर्दक्षिणाभिः समर्थयत्यर्थयति सन्दक्षिणाभिर्दक्षिणाभिः समर्थयत्यर्थयति सगो समर्थयति अर्थयति शतमानं भवति शतायुः पुरुषस्येन्द्रियः आयुष्येवेन्द्रिये प्रतिष्ठति हरिः ओम्
ॐ